एकं नित्यं विमलमचलं सर्वदा साक्षिभूतं भवातीतं त्रिगुणरहितं सद्गुरुं त्वं नमामि। अखिलमण्डलाकारं व्यक्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ओम श्री भगवते वासुदेवाय। अर्जुन विषाद योगम् धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सव मामका पाण्डवाश्चैव किं कुर्वत सञ्जय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं दृढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् स्पष्टैतान् पाण्डुपुत्राणम् आचार्यं महतीं क्षमं दृढां द्रुपदपुत्रेण तव शिष्येन धीमताम्। तत्र सूरमहेश्वासा भीमार्जुन समायुधे युयुधान विराटश्च द्रुपदश्च महारथः। धृष्टकेतुश्च कीर्तानः काशीराजश्च विरजवान् पुरुजित् कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामन्युश्च विक्रान्त्य मुत्यमौजाश्च विरजवान् सौभद्रा द्रौपदेयश्च सर्व एव महारथः। अस्माकं तु विशिष्टाये तानि बोधयत्युत्तमं नायकामम सैन्यस्य संज्ञार्थं तनब्रवीते भवान् भीमश्च कर्णश्च ग्रीवश्च समितिञ्जयः अश्वत्थामाभिकर्णश्च सौम्याजोतिर्जयद्रथः अन्ये च बहवः शूरा मदर्थे तत्त्वजीवितः नानाशस्त्रप्रहरणः सर्वे युद्धाविशारदः। अपर्याप्तं तदस्माकं बलं भीष्माभिरस्थितं पर्याप्तं दिदमेतेषां बलं भीमाभिरस्थितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरस्कन्दो भवन्तु सर्व एव हे। तस्य सञ्जनयन् हर्षं कुरुवृभ्य पितामहः सिंहनादं विनोदच्च